विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्।
रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। महादेवाय
महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्।
रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिवः प्रचोदयात् तन्नः शिवः प्रचोदयात्। ॐ
प्रचोदयात् तन्नः शिव प्रचोदयात् ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिव प्रचोदयात् तन्नः शिव प्रचोदयात् ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिव प्रचोदयात् तन्नः शिव प्रचोदयात् ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिव प्रचोदयात् तन्नः शिव प्रचोदयात् ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिव प्रचोदयात् तन्नः शिव प्रचोदयात् ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिव प्रचोदयात् तन्नः शिव प्रचोदयात् ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिव प्रचोदयात् तन्नः शिव प्रचोदयात् ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिव प्रचोदयात् तन्नः शिव प्रचोदयात् ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिव प्रचोदयात् तन्नः शिव प्रचोदयात् ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिव प्रचोदयात् तन्नः शिव प्रचोदयात् ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिव प्रचोदयात् तन्नः शिव प्रचोदयात् ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिव प्रचोदयात् तन्नः शिव प्रचोदयात् ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिव प्रचोदयात् तन्नः शिव प्रचोदयात् ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिव प्रचोदयात् तन्नः शिव प्रचोदयात् ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिव प्रचोदयात् तन्नः शिव प्रचोदयात् ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिव प्रचोदयात् तन्नः शिव प्रचोदयात् ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिव प्रचोदयात् तन्नः शिव प्रचोदयात् ॐ महादेवाय विद्महे रुद्ररूपाय धीमहि तन्नः शिव प्रचोदयात् तन्नः शिव प्रचोदयात्
प्रचोदयात्